ॐ श्री गणेशाय नमः। बिल्वाष्टकम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम्। त्रिशाखै बिल्वपत्रैश्च अच्छिद्रै कोमलै शुभै तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। सालग्रामेषु विप्रेषु तटाके वनकूपयो यज्ञकोटिसहस्रस्य एकबिल्वं शिवार्पणम्। दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम्। उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वं शिवार्पणम्। बिल्वाष्टकम् इदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात्। ॐ नमः शिवाय। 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 सर्वमंगल।